ओम श्री परमात्मने नमः अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते येदत्यो वेत्ति सम्प्राहुः क्षेत्रज्ञ इति तत्त्वितः क्षेत्रज्ञं चापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ञानं मतं मम तत्क्षेत्रैयच्च यातृक् च यद्विकारि यदश्चयत् सचयो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विदितैः पृथक् ब्रह्मसूत्रपदैश्चैव केतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि तसैकञ्च पञ्चचेन्द्रियगोचराः इच्छादेशसुखं दुःखं सङ्घातश्चेतनाधृतिः येदक्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमजं वित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधिदुः गदोषानुदर्शनम् असक्तिनरविष्वङ्कः पुत्रदारगृहातिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरौह्यभिचारिणि दिदिक्तदेशसेवित्वम् अरतिर्जनसंसति अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनं वेदज्ञानमिति प्रोक्तम् अज्ञानैयदतोऽन्यथा ज्ञेयैस्तत्र वक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोऽक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृच्च तज्ञेयं ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तद्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृति सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एदति ज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विध्यनाधीवुपावपि विकारां सगुणांश्चैव
प्रकृति संभवान कार्य कारण कर्तृत्वे हेतु प्रकृति रुच्यते पुरुष सुख दुखा नाम भोक्तृत्वे हेतु रुच्यते पुरुष प्रकृति तो ही भुंते प्रकृति दान गुणान कारण गुण संगोस्य सदसत्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः ययेवौ वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये देवमजानन्तः श्रुत्वान्येत्युपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रचेत्यज्ञसंयोगयोगात् तद्विद्धि भरदर्शभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् विनश्यत्वविनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यथा भूतप्रदग्भावम् एकस्थमनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्मम् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाश यत्येगः कृष्णलोकमिमं रविः क्षेत्रं क्षेत्री तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विधिर्यान्ति ते पराम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानाज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः नितज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलयेनौ यदन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय
मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहत्योनिः अहं बीजप्रतः पिता सत्त्वं रजस्तमयिति गुणाः प्रकृतिसम्भवाः निभध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वन्निर्मलत्वात् प्रकाशगमनायकम् शुकसङ्केन बध्नाति ज्ञानसङ्केन चानग रजोरागात्मगौ विद्धि कृष्णसङ्गसमुद्भवम् सन्निबध्नाति कौन्तेय कर्मसङ्केन देहिनम् तमस्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः सन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्चयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानयता तथा विद्यात् विवृद्धं सत्त्वमित्युत लोभौ प्रवृत्तिरारम्भः कर्मणा समस्पृहा रजस्येतानि जायन्ते विवृद्धे भरदर्शभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोक एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयै याति देहभृत् ततोद्यमविदा लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं बलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परौ वेत्ति मद्भावं शोधिगच्छति गुणान्नेतानीत्यत्रीन् देहि देहसमुद्भवान् जन्ममृत्युजरा दुःखैर्विमुक्तो मृदमश्नुते अर्जुन उवाच कैलिङ्गैः स्त्रीन् गुणान्नेतान् अथो भवति प्रभो किमाचारः कथं चैतान् त्रिगुणानतिवर्तते श्रीभगवानुवाच प्रकाशंश्च प्रवृत्तिं च मोघमेव च पाण्डव न त्वेष्टि सम्प्रवृद्धानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखं स्वस्थः
समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्छयोग्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ श्रीपरमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमतःशाकम् अश्वत्थं प्राहुरव्ययं चन्तांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोत्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूल्यान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्कशस्त्रेण दृढेन चित्वा ततः पतन् तत्परिमार्पितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चात्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहादिदसङ्कदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्घैः गच्छन्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्वा न निवर्तन्ते दद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि भाषयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि पुण्यानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यकथं तेजः जगद्भासयतेऽखिलं यच्छन्द्रमसि यच्छाप्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि
यशमोजसा पुष्णामीषौषधि सर्वाः सोमो भूत्वा रसात्मकः अहौ वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्तं च दुर्विधं सर्वस्य चाहं श्रुतिसन्निविष्टः मत्तस्मृतिज्ञानमबोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत्येदविदेवचाकं द्वाविमौ पुरुषौ लोके चरश्चाक्षर एव च चरस्सर्वाणि भूतानि कूढस्थोऽक्षर उच्यते उत्तमौ पुरुषस्तन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्व्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव वसम्मूढः जानाति पुरुषोत्तमं सर्वविद्भजति मां सर्वभावेन भारत इति कुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्भुत्वा भुक्तिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरिः ओम्।